नमो नमः। मम नाम विकास छोरा। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री महाराजा रणवीर सिंह परिसरस्य शिक्षाशास्त्र विभागस्य छात्रः अस्मि। अधुना मम विषयः अस्ति माध्यमिक शिक्षामण्डलानां परीक्षार्थं विविधसौविध्यानि। प्रस्तावना। अद्यतनकाले शिक्षाप्रणाली अत्यन्तं विकसिता अस्ति। माध्यमिक शिक्षामण्डलानि सेकेंडरी एजुकेशन बोर्ड्स परीक्षार्थीनां कृते विविधसौविध्यानि प्रदानयन्ति। एतेषां सौविध्यानां कृते विविधसौविध्यानि प्रदानयन्ति। एतेषां सौविध्यानां मुख्यं लक्ष्यं परीक्षार्थिनां सुविधा, निष्पक्षता, सफलता च सुनिश्चितमस्ति। माध्यमिकशिक्षामण्डलानां स्वरूपम्। माध्यमिकशिक्षामण्डलानि तानि संस्थानि सन्ति ये विद्यालयशिक्षां, पाठ्यक्रमं, परीक्षां च नियोजयन्ति। एतानि मण्डलानि विद्यार्थिनां सम्यक् मूल्याङ्कनं कुर्वन्ति। परीक्षार्थं प्रमुखानि सौविध्यानि। ऑनलाइन पञ्जीकरणम्, ऑनलाइन रजिस्ट्रेशन इति कथ्यते आङ्ग्लभाषामाध्यमेन। अद्य सर्वाणि मण्डलानि ऑनलाइन पञ्जीकृतस्य सुविधा ददाति। विद्यार्थिनः स्वगृहे एव आवेदनं कर्तुं शक्नुवन्ति। प्रवेशपत्रदानं, एडमिट कार्ड फेसिलिटी। परीक्षार्थिभ्यः समये प्रवेशपत्रम्, एडमिट कार्ड प्रदीयते। अनेन परीक्षाकेन्द्रे प्रवेशः सुलभः भवति। समयसारणी, टाइम टेबल यथा परीक्षायाः पूर्वं स्पष्ट समयसारणी प्रकाशितो अस्ति। विद्यार्थिनः तदनुसारं स्वाध्यायं नियोजयन्ति। डिजिटल संसाधनानि। माध्यमिकमण्डलानि ई-लर्निंग सामग्री, नमूना प्रश्नपत्राणि, अभ्यासपत्राणि च प्रदानयन्ति। एतेन अध्ययनं सुलभं भवति। विशेष सहायता, स्पेशल फैसिलिटीज। विकलांग परीक्षार्थिनां कृते विशेष सौविध्यानि यथा अधिकः समयः, लेखकः, पृथक् कक्षाः इत्यादि दीयन्ते। पारदर्शि मूल्याङ्कनम्। उत्तरपुस्तिकानां निष्पक्षं मूल्याङ्कनं क्रियते। किञ्च पुनर्मूल्याङ्कनस्य री-इवाल्युएशन् अपि अवसरः दीयते। परिणामप्रकाशनं, रिजल्ट डिक्लेरेशन्। परिणामाः समये ऑनलाइन माध्यमेन प्रकाशिताः सन्ति। विद्यार्थिनः परिणामं शीघ्रं ज्ञातुं शक्नुवन्ति। परामर्शसेवा, काउन्सेलिंग सर्विस। केषाञ्चित् मण्डलानां द्वारा परीक्षापूर्वं परामर्शकार्यक्रमाः आयोज्यन्ते। एतेन विद्यार्थिनां मानसिकदबावः न्यूनः भवति। एतेषां सौविध्यानि लाभाः विद्यार्थिनां ज्ञानं, समयस्य संरक्षणम्, अध्ययनस्य सुलभता, मानसिकतनावस्य न्यूनता, निष्पक्षपरीक्षाप्रणाली, परिणामेषु पारदर्शिता। नमो नमः। धन्यवादः।